वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः आदौ स्वागतं व्याहरामि। अहम् SLP आञ्जनेय शर्मा। अद्य संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषाम् अध्यापयामि। आदौ पाठ्यस्य मुख्याः अंशाः सामान्यतया सूच्यन्ते। एकः अवतरणिका ग्रन्थविचारः, द्वितीयः परिभाषार्थः, तृतीयः परिभाषार्थस्य लक्ष्येषु समन्वयः, चतुर्थः परिभाषायां ज्ञापकं किं, पंचमः सुप्तिङन्तं पदम् इति सूत्रे भाष्ये निर्दिष्टा एषा परिभाषा। एवं तत्तत् संदर्भानुसारेण अन्ये केचन विषयाः अध्याप्यन्ते। इदानीं संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति। अस्याः परिभाषायाः अवतारिका एवं दत्ता ग्रन्थकारेण नन्वेवं तरप्तमपौघः इत्यादिना तरबन्तादेः संज्ञा स्यात्। अत आह संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति। अत्र पुनः एवं शब्दस्य अर्थः एवं स्वीकर्तुं शक्यते। यदि प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा स्वीक्रियेत तदा अयं दोषः भवति इति वा, अथवा प्रत्ययग्रहणे यस्मात् सविहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा स्वीकारे ये दोषाः प्रसक्ताः तेषां दोषाणां पूर्वपरिभाषाभिः वारणेपि अवारितः अन्यः कश्चन दोषः वर्तते, तादृशदोषस्य वारणं कथम् इत्यपि अत्र अस्माभिः ऊहितुं शक्यते। यथा कथञ्चित् इत्युक्ते इदानीं सामान्यतः प्रत्ययग्रहणे तदादि तदन्तांशयोः उपस्थितिर्भवति इति तु स्पष्टम्। एवं स्वीकारे स्यतासील् रुलुटोः सुपि च इत्यादौ दोषः आगतः। तादृशदोषपरिहाराय प्रत्ययग्रहणे च पञ्चम्याः इति परिभाषान्तरं स्वीकृतं। तया परिभाषया ते दोषाः वारिताः। अनन्तरं कुमारी ब्राह्मणी रूपा इत्यादौ दोषः प्रसक्तः। तादृशदोषवारणाय उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा स्वीकृता। तादृशदोषाः वारिताः। अनन्तरं परमकारीषगन्धी पुत्र इत्यत्रैव अतिकारीषगन्ध्या पुत्र इत्यत्रापि सम्प्रसारणं प्राप्नोति इति दोषः शङ्कितः। एतत् सर्वं परिभाषा प्रत्ययग्रहणपरिभाषा स्वीकारे एव। तस्य दोषस्य परिहाराय स्त्रीप्रत्यये चादुपसर्जनेन इति परिभाषा स्वीकृता। तस्य दोषस्य परिहारश्च कृतः। अनन्तरम् अन्या काचन शङ्का वर्तते। तादृश शङ्कापरिहाराय इयं परिभाषा अस्माभिः अङ्गीकर्तव्या वर्तते। इदानीं का सा शङ्का इत्युक्ते प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा स्वीकारे सा परिभाषा तरप्तमपौघः इत्यादि संज्ञासूत्रेष्वपि यत्र प्रत्ययग्रहणम् अस्ति तत्रापि प्राप्नोति। ततश्च तरबन्त तदादेः तमबन्त तदादेः घसंज्ञा भवति चेत् ब्राह्मणितरा, अतिशयेन ब्राह्मणी ब्राह्मणितरा इति यः ब्राह्मणितरा शब्दः घसंज्ञको भवति। यतोहि सः इदानीं तरबन्तः, ब्राह्मणितमा इत्युक्ते तमबन्तः, एवं गौरितरा गौरितमा, एतादृश तरप्तमबन्तशब्दा एव घसंज्ञका भवन्ति। तत्तु नेष्टं केवलं तरप्तमपोरेव घसंज्ञा इष्टा। तत्तु इष्टा न सिद्ध्यति, अनिष्टा च घसंज्ञा ब्राह्मणितरा इत्यादेः प्राप्नोति। तथा सति कुमारी ब्राह्मणितरा इत्यादौ घरूप कल्प चेलड् ब्रुव गोत्र मत हतेषु ञोनेकाचो ह्रस्वः इति सूत्रेण
तरबंत तदादौ ब्राह्मणितरा शब्दे परे कुमारी शब्द घटकस्य ईकारस्य ह्रस्वापत्तिः। यदि ब्राह्मणितरा शब्दस्य तर प्रत्ययान्तस्य घसंज्ञा स्यात् तदा कुमारी ब्राह्मणितरा इत्यत्र ब्राह्मणितरा शब्दे घसंज्ञके परे कुमारी शब्दस्य ह्रस्वः प्राप्नोति। सः नेष्टः ब्राह्मणीतरा इत्यत्र ब्राह्मणी शब्दस्य ह्रस्वः इष्टः, सः न प्राप्नोति। कुतः? तरबन्तस्य परत्वाभावात्। एवं अत्र एतत् अनिष्टवारणं कथम् इष्टसाधनं च कथम् इति शंका। एतादृश शंका समाधानाय अवतारिता एषा परिभाषा। संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति। अस्याः परिभाषायाः अर्थः कः इति पश्यामः। प्रथमतः संज्ञाविधौ इत्युक्ते संज्ञाविधायक सूत्रे इत्यर्थः। इत्युक्ते न केवलं संज्ञाविधायक सूत्रे प्रत्ययो यत्किंचित् प्रत्ययम् उद्दिश्य संज्ञा यत्र संज्ञा विधीयते तादृश संज्ञाविधायक शास्त्रे। यथा तरप्तमपौघः इत्यत्र तरप्तमपौ प्रत्ययौ तौ प्रत्ययौ उद्दिश्य घसंज्ञा विधीयते, अतः अयं संज्ञा विधिः। एतादृश संज्ञा विधौ यत्र प्रत्ययग्रहणम् अस्ति तत्र प्रत्ययग्रहण परिभाषया प्राप्तं तदादि इति शब्दम् अध्याहृतं शब्दस्वरूपं वा विशेष्यं कृत्वा प्रत्ययग्रहण परिभाषया यः तदन्तविधिः प्राप्तः सः न भवति इति परिभाषायाः अर्थः। पुनः एकवारं स्मार्यते, अत्र तदादीति शब्दम् अध्याहृतं शब्दस्वरूपं वा विशेष्यं कृत्वा इति उक्तं। तत्र प्रत्ययग्रहणे यस्मात् सभीतस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाम् उत्सर्गभूतायां तत्र यस्मात् प्रत्ययविधिस्तदादि प्रत्यये इति विभक्तवाक्येन तदादीत्युपतिष्ठते। तदादि शब्दं विशेषीकृत्य प्रत्ययेन तदन्तविधिः प्रत्ययेन येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः सम्पाद्यते इति केचन वदन्ति। तथा न शब्दस्वरूपं किञ्चित् अध्याह्रियते, तादृश शब्दस्वरूपस्य तदादि इति प्रत्ययश्च विशेषणं भवतः तेन प्रत्ययेन तदन्तविधिर्भवति। तथा च प्रत्ययान्तं शब्दस्वरूपं यञ् विधानावध्यादि यञ् यस्माद्विहितः तदादि तदन्तं शब्दस्वरूपम् इत्येवं रूपेण अर्थः वर्णनीयः इति पूर्वं परिभाषायाम् अस्माभिः ज्ञातं वर्तते। तन्न विस्मर्तव्यं। तत् मनसि निधायैव अत्र मया तदादि शब्दम् अथवा अध्याहृतं शब्दस्वरूपं वा इति तादृश मतभेदानुसारेण मया एवम् उक्तं। तथा च पुनः संक्षेपेण प्रत्ययग्रहण परिभाषा लब्धं तदादिं वा अध्याहृतं शब्दस्वरूपं वा विशेष्यं कृत्वा प्रत्ययग्रहण परिभाषया यः तदन्तविधिः प्राप्तः सः न भवति इति परिभाषार्थः। तरप्तमपौघः इत्यादेः संज्ञाविधायक सूत्रत्वेन तत्रत्य प्रत्ययेन तदादि तदन्तांशयोः अनुपस्थितत्वात् प्रकृत परिभाषा बलात् तरप्तमपोरेव घसंज्ञा भवति। ब्राह्मणितरा इत्यस्य घसंज्ञा अभावात् कुमारी ब्राह्मणितरा इत्यत्र कुमारी शब्दस्य ह्रस्वापत्तिरूपदोषो नास्ति इति संदर्भस्य अर्थः अस्माभिः ग्रहीतुं शक्यते। इदानीं पूर्वपाठेषु क्वचित् मया एवमुक्तं संज्ञाविधौ इत्युक्ते संज्ञाश्रयविधौ इति स्वीकृत्य कदाचित् घरूपकल्प इत्यादि सूत्रेण भीतः ह्रस्वः घ इति संज्ञाम् आश्रित्य ह्रस्वो विहित इति कृत्वा सः संज्ञाविधिः इति केनचित् एकदेशिना
क्वचिदुक्तं परन्तु तन्न समीचीनम् अत्र संज्ञाविधिः नाम घरूपकल्प इत्यादि विधिः न किन्तु यत्र साक्षात् प्रत्ययम् उद्दिश्य संज्ञा विधीयते स एव संज्ञा विधि शब्देन ग्राह्यः इति अस्माभिः मनसि सर्वथा धारणीयम्। सुप्तिङन्तं पदम् इति सूत्रे अंतग्रहणम् अस्याः परिभाषायाः ज्ञापकम्। तत्र सूत्रे अंतग्रहणं किमर्थं सुप्तिङौ पदम् इति कृतेपि प्रत्ययग्रहणे यस्मात् सभीतस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषया तदादि इत्यस्य तद्विशेष्यक तदन्तस्य च उपस्थितौ सुबन्त तदादिः तिङन्त तदादिश्च पदसंज्ञकौ स्याताम् इत्यर्थेन पदसंज्ञा सिद्धौ तत्र कृतम् अंतग्रहणं व्यर्थं सत् संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषां ज्ञापयति। यदा अस्माभिः किञ्चित् ज्ञापकं प्रदर्श्यते तदा ज्ञापन वर्णन काले ज्ञाप्यांशम् असिद्धं कृत्वा ज्ञाप्यांशः नास्तीति मत्वा अस्माभिः ज्ञापन प्रकारः द्रष्टव्यः। इत्युक्ते यदि संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा नास्ति तदा सुप्तिङौ पदम् इत्यत्र इत्येतावन्मात्रोक्तावपि प्रत्ययग्रहण परिभाषया तदादि तदन्तांशोपस्थितिर्भवति इति सुप्तिङन्तयोरेव पदसंज्ञा सिद्ध्यति इति कृत्वा तत्र कृतम् अंतग्रहणं व्यर्थं सत् इमां परिभाषां ज्ञापयति इति। सर्वत्रापि एषैव रीतिः ज्ञापनवर्णनकाले ज्ञाप्यांशः नास्ति इति कृत्वा अस्माभिः ज्ञापनस्य वर्णनं कार्यं। ततश्च ज्ञापितायां तु परिभाषायां सुप्तिङौ पदम् इति सूत्रे कृते संज्ञाविधित्वेन तदन्तविधेः अभावात् रामः पचति इत्यादौ सुप्तिङन्तयोः पदसंज्ञा न स्यात्। यतोहि इदानीं परिभाषा अस्ति तदन्तग्रहणं नास्ति अतः सुप्तिङोरेव पदसंज्ञा स्यात्। रामः पचति इति सुप्तिङन्तयोः पदसंज्ञा न स्यात्। तदर्थं सुप्तिङन्तं पदम् इति सूत्रे कृतम् अंतग्रहणं चरितार्थम्। इदं स्वांशे चारितार्थ्यम्। अन्यत्र फलं तु क्तक्तवतु निष्ठा इत्यादि संज्ञासूत्रेषु प्रत्ययग्रहणेन तदन्तविधेः अस्वीकारः। तत्र ज्ञापनस्थले पुरतो वैयर्थ्यं पश्चात् किञ्चित् अर्थकल्पनं स्वांशे चारितार्थ्यम् अन्यत्र फलम् इति अंशचतुष्टयं प्रतिपादनीयं भवति। परिभाषेन्दुशेखरादिषु एतत् सर्वं कौमुदी पठनकाले सर्वं ज्ञातमेव। तथापि परिभाषेन्दुशेखर पठनकाले येपि एते अंशाः सूक्ष्मरूपेण बुद्धौ भवन्ति ग्रन्थकर्तॄणां मनसि अध्यापकानां विद्यार्थिनां च मनसि भवन्त्येव। तथापि स्पष्टतायै मया एकवारं पुनः स्मारितं। तत्र एवं पुरतो वैयर्थ्यं वर्तते अंतग्रहणस्य वैयर्थ्यम् अनन्तरं पश्चात् किञ्चित् अर्थकल्पनम् इत्युक्ते समास संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषायाः कल्पनम् अनन्तरं स्वांशे चारितार्थ्यम् इत्युक्ते रामः पचति इत्यादि सुप्तिङन्तयोः पदसंज्ञा सिद्धये सुप्तिङ्मात्रस्य पदसंज्ञा वारणाय सूत्रे अंतग्रहणं चरितार्थम् एतत् स्वांशे चारितार्थ्यम्। अन्यत्र फलं किम् इत्युक्ते त्यक्तवतु निष्ठा इत्यादि संज्ञासूत्रेषु प्रत्ययग्रहणेन तदन्तविधेः अस्वीकारः तदन्तविधेर्वारणं फलम्। अन्यत्र फलं तत्र त्यक्तवतु निष्ठा इति सूत्रे तदन्तविधि स्वीकारे किं भवति इति विचारयामः। तप्रत्ययान्त तदादेः त्यक्तवतु निष्ठा केवलं तप्रत्ययम् आश्रित्य विवरणं करोमि।
एतदेव विवरणं तव तु प्रत्ययस्थलेपि भवति। तप्रत्ययान्त तदादेः निष्ठासंज्ञा भवति। तथा च निष्ठासंज्ञा भवति चेत् दृशत्तीर्णः इत्यादौ तीर् इत्यत्र धात्ववयव तकारस्यापि रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रेण नकारादेशः प्रसज्येत। धात्ववयवतकारस्यापि निष्ठा प्रत्ययावयवतकारस्य तु नकारादेशः इष्टः, धात्ववयवतकारस्य तु नेष्टः, तस्यापि प्राप्नोति। इदानीम् आपत्तिः। इदानीं रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रस्य सामान्यतः कः अर्थः? रदाभ्यां परीभूतस्य निष्ठावयवतकारस्य नकारादेशः पूर्वस्य दस्य च नकारादेशः स्यात् इति सिद्धान्तसम्मतः सूत्रार्थः। भिद्ता भिन्ना भिन्नम् इत्यादौ समन्वयः भवति, परन्तु एतत् परिभाषा अभावे प्रत्ययग्रहण परिभाषया तप्रत्ययान्त तदादेः निष्ठासंज्ञायां रदाभ्याम् इति सूत्रस्य अर्थः कथं भवति? रेफदकाराभ्यां परीभूतः यः निष्ठान्त तदादिः तदवयवः यः तकारः तस्य नकारादेशः स्यात् इत्येवं रूपेण अर्थः भवति। इदानीं त्रुधातोः निष्ठाप्रत्यये तत्र धातुसम्बन्धिकार्येषु कृतेषु तीर्ण इति भवति, दृषच्छब्देन सह समासे दृषत्तीर्ण इति भवति। तत्र दृषद् तीर् ता इति दशायां तीर् इत्यत्र धात्ववयवतकारस्यापि नकारादेशः स्यात्। यतोहि इदानीं निष्ठान्त तदादिः तप्रत्ययान्त तदादिः निष्ठासंज्ञको भवति। इदानीं तप्रत्ययान्त तदादिः कः? तीर्ण इति भवति, तीर्ता इति भवति। अतः तत्र यथा तप्रत्ययावयवतकारस्य नकारादेशः एवं धात्ववयवतकारस्यापि नकारादेशः प्राप्नोति। एतत् परिभाषा स्वीकारे तु केवल प्रत्ययस्यैव निष्ठात्वेन तीर्थ इत्यस्य निष्ठात्वाभावात् इति संपूर्णस्य तीर्थ इति संपूर्णस्य निष्ठात्वाभावात् दृषत्तीर्ण दृषद् तीर्थ इति दशायाम् एतत् परिभाषा स्वीकारे तु केवल प्रत्ययस्यैव निष्ठात्वेन तीर्थ इति संपूर्णस्य निष्ठात्वाभावात् दृषत्तीर्ण इत्यादौ तीर् इत्यत्र धात्ववयवतकारस्य नकारादेशापत्तिरूपदोषो न भवति इति अस्य ग्रन्थस्य अभिप्रायः। अत्र अंतग्रहणस्य सूत्रे अंतग्रहणस्य स्वांशे चारितार्थ्यम् अस्माभिः लक्ष्येषु ज्ञापितस्य अर्थस्य लक्ष्येषु समन्वयः कृतः, अन्यत्र फलम् इत्यादिकं सर्वं प्रदर्शितं, परन्तु मध्ये कश्चित् शङ्कते अत्र परिभाषायां ज्ञापितायामपि अंतग्रहणस्य चारितार्थ्यं नास्ति खलु इति कश्चित् शङ्कते। यतोहि स्वांशे चारितार्थ्यम् इति अवश्यं प्रदर्शनीयं। मया पूर्वमुक्ते पुरतो वैयर्थ्यं पश्चात् किंचित् अर्थकल्पनं स्वांशे चारितार्थ्यम् अन्यत्र फलम् इत्यादिकं सर्वं प्रदर्शनीयम् इत्युक्तं खलु। तत्र स्वांशे चारितार्थ्यम् इत्यपि एको अंशः। तत्र का शङ्का? परिभाषायां ज्ञापितायामपि अंतग्रहणस्य साफल्यं नास्ति इति। कथम्? अत्र सुप्तिङ्मात्रस्य पदत्वेपि परिभाषा ज्ञाप्यताम्, अंतग्रहणं नास्ति, न च सुप्तिङ्मात्रस्यैव पदत्वं भवति। एवं सुप्तिङ्मात्रस्य पदत्वेपि पदस्य इत्यादौ विधिप्रदेशे पदपदेन सुप्तिङ्रूपप्रत्यययोरेव उपस्थानात् तत्र प्रत्ययग्रहण परिभाषया तदादि तदन्तांशौ सिद्ध्यते एव। संज्ञाविध एषा परिभाषा संज्ञाविधौ तदन्तविधिं निषेधति, परन्तु विधिस्थले तु नैव निषेद्धुं प्रभवति। अतः अत्र पदपदेन सुप्तिङोरेव ग्रहणं, प्रदेशे विधिप्रदेशे पदपदेन सुप्तिङोः उपस्थितिर्भवति,
तत्र इदानीं विधिप्रदेशे पुनः प्रत्ययग्रहणपरिभाषया तदादि तदन्तांशौ सिद्ध्यत एव इति सुप्तिङन्तम् इति सूत्रस्थं अंतग्रहणं निरर्थकमेव खलु। अंतग्रहण अभावेपि सुप्तिङ्गमात्रयोः पदत्वे कृतेपि अथवा पदसंज्ञायां कृतायामपि विधिस्थले पदपदेन प्रत्यययोः उपस्थानात् प्रत्ययग्रहणपरिभाषया तदादि तदन्तांशयोः उपस्थितौ सुप्तिङन्तस्यैव पदसंज्ञा सिद्ध्यति इति कृत्वा अत्र सूत्रे कृतम् अंतग्रहणं व्यर्थमेव, तस्य चारितार्थ्यं नास्ति इति शंकितुः अभिप्रायः। अत्र इदं समाधानं। प्रत्ययग्रहणपरिभाषा प्रत्ययमात्रग्रहणे प्रवर्तते, न तु प्रत्ययाप्रत्ययग्रहणे इति पूर्वं प्रत्ययग्रहणपरिभाषा अध्ययनावसरे ज्ञातम् अस्माभिः। अन्यथा उगितश्च इत्यत्र उगित्वं प्रत्ययाप्रत्ययवृत्तिधर्मः, न केवलं प्रत्ययवृत्तिधर्मः। अतः तत्रापि प्रत्ययग्रहणपरिभाषा प्रवृत्तौ बहुगोमति इत्यादौ ङीप् न स्यात् इत्यादि दोषाः अस्माभिः दृष्टाः। अतः प्रत्ययमात्रग्रहणे एव एषा परिभाषा, एषा इत्युक्ते प्रत्ययग्रहणपरिभाषा प्रवर्तते, प्रत्ययाप्रत्ययग्रहणे न प्रवर्तते इति पूर्वम् अस्माभिः सम्यक् ज्ञातम् अस्ति। इ प्रकृते पदत्वं न प्रत्ययमात्रवृत्तिधर्मः। शंकित्रा यथा उक्तं पदपदेन प्रत्यययोः उपस्थितिर्भवति, अतः प्रत्ययग्रहणपरिभाषा प्रवर्तते इति तत् न समीचीनं। यतः पदपदेन प्रत्ययमात्रस्य उपस्थितिः न भवति। यतोहि सुप्तिङौ पदम् इति सूत्रेण पदसंज्ञा सुप्तिङोः एव उक्ता, परन्तु पदसंज्ञा विधायक सूत्रं न केवलम् एतत् सुप्तिङौ पदम् इत्येव न, अपितु स्वादिष्वसर्वनामस्थाने इति सूत्रेणापि पदसंज्ञा विधीयते। तत्र तस्य सूत्रस्य अर्थः कः? कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं प्रकृतिरूपं पदसंज्ञं स्यात् इति तस्य सूत्रस्य अर्थः। यथा जलमुग्भ्याम् इति भ्यामन्तस्य पदसंज्ञा सुप्तिङन्तं पदम् इति सूत्रेण भवति, परन्तु जलमुच्चु भ्याम् इत्यत्र भ्यां प्रत्यये परे जलमुच् इति प्रकृतिभागस्य स्वादिष्वसर्वनामस्थाने सूत्रेण पदसंज्ञा भवति। पदत्वे चोक्कुः इति सूत्रेण कुत्वं भवति, जलमुग्भ्याम् इति भवति। अतः इदानीं स्वादिष्वसर्वनामस्थाने इत्यपि पदसंज्ञाविधायकं सूत्रं यदा परिशील्यते, इदानीं पदपदं प्रत्ययमात्रं बोधयति वा प्रकृतिमपि बोधयति वा इति विचारणे पदपदं प्रत्ययं बोधयति प्रकृतिमपि बोधयति इति अवश्यम् अस्माभिः ज्ञातव्यम्। एतत् सूत्रविहितं पदत्वं प्रकृतिवृत्तिधर्मः। अतः पदत्वस्य प्रत्ययाप्रत्ययवृत्तिधर्मत्वेन प्रत्ययग्रहणपरिभाषायाः अप्रवृत्य पदस्य इत्यादि विधिप्रदेशेषु तदादि तदन्तांशयोः उपस्थितेः अभावेन पदपदेन सुप्तिङ्रूपप्रत्यययोरेव उपस्थानं स्यात्, तच्च नेष्टं। पदपदेन सुप्तिङन्त उपस्थितिरेव इष्टा, तच्च सुप्तिङन्तं पदम् इति सूत्रे अंतग्रहणं विना न संभवति इति अंतग्रहणं स्वांशे चरितार्थमेव। अतः अंतग्रहणस्य स्वांशे चारितार्थ्यं वर्णितम्। एवं स्वांशे चरितार्थत्वस्य सत्वात् परिभाषा ज्ञापनप्रकारः सर्वोऽपि सुस्थ एव इति सिद्धम्। इदानीम् इयं परिभाषा सुप्तिङन्तं पदम् इति सूत्रभाष्ये स्पष्टतः वर्णिता वर्तते। तत्र भाष्ये एवं अस्ति, अंतग्रहणं किमर्थं न सुप्तिङ पदम् इत्येव उच्येत, केन इदानीं तदन्तता भविष्यति? तदन्तविधिना इति प्रथमं ग्रन्थः अस्ति। तत्र
सुप्तिं इति इत्येतावन्मा सुप्तिं पदम् इत्येतन्मात्रोक्तावपि प्रत्ययग्रहणपरिभाषया अथवा तदन्तविधिना सुप्तिङन्तस्य पदसंज्ञा सिद्ध्यति किमर्थम् अन्तग्रहणम् इति। अनन्तरम् अत उत्तरं पठति पदसंज्ञायाम् अन्तग्रहणम् अन्यत्र संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधि प्रतिषेधार्थम्। पदसंज्ञायाम् अन्तग्रहणं क्रियते ज्ञापकार्थम् अथवा ज्ञापनार्थम्। किं ज्ञाप्यम्? एतद् ज्ञापयत्याचार्यः अन्यत्र संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्न भवति इति। इदानीम् अन्यत्र इति किमर्थम् इत्युक्ते अत्र तु अन्तग्रहणम् अस्त्येव, एतद् भिन्ने संज्ञाविधौ तक्तवतु निष्ठा तरप्तमपौघः इत्यादि संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्न भवति इति ज्ञापयति आचार्यः। किम् एतस्य ज्ञापने प्रयोजनं? तरप्तमपौघः तरप्तमबन्तस्य न भवति घसंज्ञा। किञ्च स्यात् यदि तरप्तमबन्तस्य यदि घसंज्ञा भवति तर्हि किम् अनिष्टं स्यात् इत्युक्ते कुमारी गौरितरा घादिषु नद्या ह्रस्वो भवति इति ह्रस्वत्वं प्रसज्येत इति उक्तं। तथा च इदानीं संज्ञाविधौ प्रत्ययग्रहणे अन्यत्र संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति वचनभाष्यग्रन्थपरिशीलने संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषास्वरूपं भाष्ये स्पष्टतया स्वीकृतं वर्तते इति ज्ञायते। एतत् अनन्तरं पुनः भाष्ये उक्तं यद् एतद् ज्ञाप्यते सनाद्यन्ताधातवः इति अन्तग्रहणं कर्तव्यं, कृत्तद्धितसमासाश्च इत्यत्र अन्तग्रहणं कर्तव्यम्। इदं तृतीयम् अन्तग्रहणं सुप्तिङन्तं पदम् इत्यत्र ज्ञापकार्थम्। द्वे तावत् क्रियेते न्यासे एव। यदप्युच्यते कृत्तद्धितसमासाश्च इति अन्तग्रहणं कर्तव्यम् अर्थवदिति वर्तते, कृत्तद्धितान्तञ्चैव अर्थवत् न केवलाः कृतः तद्धिता वा इति तत्र उक्तमस्ति। इदानीं संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा स्वीक्रियेत तदा सनाद्यन्ताधातवः सूत्रे अन्तग्रहणम् अपेक्षितम्। अन्यथा तु सनादयो धातवः इत्युक्तेपि तत्र प्रत्ययग्रहणपरिभाषया एव तदादितदन्तांशोपस्थित्या सनाद्यन्ताः इत्यर्थः सिद्ध्यति, अन्तग्रहणं न कर्तव्यं भवति। अनन्तरं सुप्तिङन्तं पदम् इति सूत्रे अन्तग्रहणं यद् ज्ञापनार्थम् अन्तग्रहणमपि अपेक्षितमेव भवति, परन्तु कृत्तद्धितसमासाश्च इति सूत्रे प्रातिपदिकसंज्ञाविधायकसूत्रे अन्तग्रहणं नास्ति, पाणिनिना न कृतं, तत् इदानीम् अवश्यकर्तव्यं भवति। यतोहि तत्र तदन्तग्रहणं प्रत्ययग्रहणपरिभाषा न भवति। अतः कृदन्तस्य तद्धितान्तस्य प्रातिपदिकसंज्ञासिद्ध्यर्थम् अन्तग्रहणं कर्तव्यं भवति इति तदुपरि दोषः आशङ्कितः। तत्र समाधानम् उक्तं द्वे तावत् क्रियेते न्यासे एव। सनाद्यन्ताधातवः इति सूत्रे अन्तग्रहणं, सुप्तिङन्तं पदम् इति सूत्रे अन्तग्रहणं च न्यास पाणिनिना कृतमेव अस्ति, तत्र अस्माभिः कर्तव्यं किमपि नास्ति। परन्तु इदानीं कृत्तद्धितसमासाश्च इत्यत्र अन्तग्रहणं कर्तव्यम् इति यदुक्तं तदपि नापेक्षितं, तद्विना एव सामर्थ्यात् तदन्तग्रहणं सिद्ध्यति। कथम् इति चेत् तत्र अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रात् अर्थवदिति पदं तत्र अनुवर्तते। अर्थवान् यः कृत् तद्धितः सः प्रातिपदिकसंज्ञं भवति इत्यर्थो वक्तव्यः। तत् अर्थवान् इति इत्यत्र अर्थः अस्य अस्ति इति अर्थवत् प्रशंसायां मतु प्रत्ययः। तत्र अन्यथा तु केवलम् अर्थवत् इत्युक्ते कृत्तद्धितानां यत्किञ्चित् अर्थवत्तं सर्वथा अस्त्येव, तत् पुनः अर्थवदिति विशेषणम् अव्यावर्तकविशेषणं निष्फलं भवति। अतः तत्र प्रशंसायां मतुपुं स्वीकृत्य लोके एकार्थीभावेन
लौकिके प्रयोगे प्रसिद्धत्वम् अर्थवत्वम् लोके प्रसिद्धार्थबोधकत्वम् लौकिकार्थवत्वम् अर्थवत्वं स्वीकार्यम् तादृश अर्थवत्वं कुरुतः तद्धितस्य वा नास्ति कुतः न कोऽपि लोके कृत्प्रत्ययं वा तद्धितप्रत्ययमात्रं वा न प्रयुङ्क्ते लौकिकानां केवलात् कृतः केवलात् तद्धिताद् वा अर्थबोधो न भवति किन्तु कृदन्तात् तद्धितान्तात् अर्थबोधः भवति अतः लौकिके प्रयोगे प्रसिद्धत्वं लौकिकार्थवत्वं कृदन्ते तद्धितान्ते एव संभवति न केवलं कृति तद्धिते वा अतः अर्थवदिति अनुवृत्ति सामर्थ्यात् अर्थवदिति विशेषण सामर्थ्यात् संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषाम् उल्लङ्घ्य अत्र प्रत्ययग्रहण परिभाषया तदादि तदन्तांशयोः ग्रहणं भवति तथा च अर्थवत् यत् कृदन्तं तद्धितान्तं समासश्च अर्थवान् यः समासः सः प्रातिपदिकसंज्ञको भवति इति तत्र अर्थः वर्ण्यते इति कृत्वा तदर्थं पुनः अन्तग्रहणं कर्तव्यं नास्ति इति भाष्यस्य अभिप्रायः अतश्च सुप्तिगन्तं पदम् इति सूत्रे अन्तग्रहणेन संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा ज्ञाप्यते तेन कानिचित् फलानि साधितानि सन्ति ये दोषाः दोषत्वेन दर्शिताः ते दोषाश्च भाष्ये एव परिहृताः अतः इयं परिभाषा भाष्यारूढा इति सिद्धं संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषायाः व्याख्यानानन्तरम् उपसंहाररूपेण कानिचित् वाक्यानि वक्तुम् उत्सहे एतत् न वस्तुतः परिभाषा संबंधी सामान्य रूपेण कश्चन विषयः प्रत्ययग्रहण परिभाषा एतत् परिभाषा संबंधी च विषयः भवति इति तदर्थम् एवम् उच्यते तत्र पंडितलोके एवं प्रसिद्धिरस्ति प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणं प्रत्ययग्रहणे च पंचम्याः उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति स्त्री प्रत्यये च अनुपसर्जनेन संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा पंचकस्य प्रत्ययग्रहण पंचकम् इति वैयाकरणलोके प्रसिद्धिरस्ति तत्र किमर्थम् एवं प्रसिद्धेः कारणं किमपि अस्माभिः आलोचनीयम् एतासु पंचस्वपि परिभाषासु प्रत्ययग्रहणपदम् अस्ति इति कृत्वा प्रत्ययग्रहणपदघटितत्वात् एतासां पंचानां परिभाषाणां प्रत्ययग्रहणपञ्चकम् इति व्यवहारः जातः स्यात् इति मम अभिप्रायः तत्र प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति प्रथमपरिभाषायां प्रत्ययग्रहण इति पदम् अस्ति प्रत्ययग्रहणे च पंचम्याः इति द्वितीयपरिभाषायां च प्रत्ययग्रहणे इति पदमस्ति उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति तृतीयपरिभाषायामपि प्रत्ययग्रहणे इति पदम् अस्ति संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति पंचमपरिभाषायामपि प्रत्ययग्रहणे इति पदमस्ति अत्र कोऽपि सन्देहः नास्ति चतसृषु परिभाषासु प्रत्ययग्रहणे इति पदं स्पष्टतया दृश्यते परन्तु स्त्री प्रत्यये चानुपसर्जनेन इति परिभाषायां प्रत्यये इत्येव अस्ति ग्रहणे इति पदं नास्ति अतः कथं भवदुक्तरीत्या इत्युक्ते मया एव पूर्वं प्रत्ययग्रहणपदघटितत्वात् प्रत्ययग्रहणपञ्चकम् इति मया अभिप्रायः प्रकटितः खलु तदनुसारेण स्त्री प्रत्यये चानुपसर्जनेन इति परिभाषायां प्रत्ययग्रहणपदाभावात् कथं अत्र अन्तर्भवति इति शंका भवति तथापि
पूर्वपाठे अस्माभिः उक्तः अंशः एकवारं स्मर्तव्यः। एषा परिभाषा प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाः अपवादभूता। अतः उत्सर्गसमानदेशाः अपवादाः इति न्यायेन अत्रापि ग्रहणपदं योजनीयं। ततश्च यथा प्रत्ययग्रहणे एव सा परिभाषा प्रवर्तते न तु प्रत्ययग्रहणे, एवं तदपवादभूता स्त्रीप्रत्यये च अनुपसर्जनेन इति परिभाषापि स्त्रीप्रत्ययमात्रग्रहणे एव प्रवर्तते न तु स्त्रीप्रत्ययग्रहणे। तत्र एवं कथनस्य फलं प्रत्ययग्रहणपरिभाषायाम् उक्तम् उगितश्च इत्यत्र प्रत्ययग्रहणपरिभाषा न प्रवर्तते। तेन यथा गोमती इत्यत्र ङीपु भवति तथा बहुगोमती इत्यत्रापि ङीपु भवति इति तत्र प्रदर्शितम्। एवं स्त्रीप्रत्यये च अनुपसर्जनेन इत्यत्रापि श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इत्यादि स्त्रीप्रत्ययमात्रग्रहणस्थले एव प्रवर्तते न तु अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रे अप्रत्यय इत्यत्र प्रत्ययपदग्रहणे इयं परिभाषा न प्रवर्तते। कुतः प्रत्ययः स्त्रीप्रत्ययो भवति अस्त्रीप्रत्ययो भवति, अतः स्त्रीप्रत्ययमात्रग्रहणाभावात् न भवति इति अस्माभिः तत्र व्याख्यातं सम्यक् अधिगतञ्च। अतः स्त्रीप्रत्यये च अनुपसर्जनेन इति यथाश्रुत परिभाषा वाक्ये ग्रहणपद अभावेपि अर्थतः परिशीलने स्त्रीप्रत्ययग्रहणे इति तत्र वर्तते एव। अतः प्रत्ययग्रहणपञ्चके एषा परिभाषा अपि अन्तर्भवत्येव इति मम आशयः। अनन्तरं कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इत्यपि प्रत्ययग्रहणस्थले एव सापि परिभाषा प्रवर्तते। सा अत्र कुतः न अन्तर्भूता इत्युक्ते तत्र प्रत्ययपदं नास्ति। कृद्ग्रहणे इति कृत् इति प्रत्ययविशेषग्रहणं वर्तते, न तु प्रत्ययपदं नास्ति, प्रत्ययग्रहणपदं नास्ति इति कृत्वा तत् अत्र न अन्तर्भावितं स्यात् इति आभाति। अतः कोऽपि हेतुः स्यात्, यदा पंडिताः प्रत्ययग्रहणपञ्चकम् इति व्यवहरन्ति तत्र किमपि निदानं स्यात्, परन्तु इदमेव तत्र निदानं स्यादिति मम यद्भातं तावत् अत्र प्रतिपादितम्। अतश्च एतादृश प्रत्ययग्रहणपरिभाषा पञ्चकस्य सम्यक् अध्ययने कुत्र प्रत्ययग्रहणे तदादिविधिः तदाद्यंशः तदन्तांशः चेति उभयं गृह्यते। कुत्र केवलं तदन्तांशः गृह्यते, केवलं तदाद्यंशः गृह्यते इत्यादिकं सम्यक् अस्माभिः ज्ञातुं शक्यते। तत्तत् सूत्रार्थः सम्यक् अवबोद्धुं शक्यते इति मे मतिः। एवं संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति, उत्तरपदाधिकारे इत्यादिषु तदन्तग्रहणं नास्ति इत्यनेन तत्र तदादिविधिर्भवति वा इति अपि सन्देहः भवति। परन्तु इदमित्थम् इति मया व्याख्यानेषु किमपि न दृष्टं, परन्तु उत्तरपदाधिकारे इत्यत्र तदाद्यंश स्वीकारेपि बाधो नास्ति। हृदयशब्दस्य हृदादेशः स्यात् यत् अण् प्रत्ययेषु परेषु इत्युक्ते यदण् प्रत्ययेषु परेषु तद्विधानावध्यादेः हृदयशब्दस्य इति अर्थः तत्र वक्तुं शक्यते। परन्तु संज्ञाविधौ प्रत्ययग्रहणे इत्यत्र तु तथा वक्तुं शक्यते वा न वा इति तु सन्देहः अस्ति, इतोपि किञ्चित् विचार्यम्। अतः एतावत्पर्यन्तं तत्र प्रत्ययग्रहणपञ्चकम् अधिकृत्य सामान्यतया यत् बुद्धौ भातं, यत् विद्यार्थिभिः ज्ञातुं शक्यं, ज्ञातुं योग्यं तादृशांशोऽपि अत्र योजितः इति एतावता अत्र अहं विरमामि। धन्यवादाः।